सौक्लीं गलां बिभ्रतीं सौवर्णां वरदारिणीं वरसुधां धौतां त्रिनेत्रोतीं महाकालीं महालक्ष्मीं सरस्वतीं त्रिशक्तिरूपिणीं देवीं दुर्गां चण्डीं नमाम्यहम्। परित्यक्त्वा देवा विविधविधदेवा कुलदया मया पञ्चाशीलैरधिकमग्रहणपरिवारे फलमिदम् नमाक्षस्याकाङ्क्षा भवविभवाञ्छा विजनमे न विज्ञानापेक्षा शशिमुखिसुखेच्छा विनमनः फलस्वाहारिणिकात्मजन्या सर्वोपकारकरणाय सदात्मचित्ताम् बालार्कायुततेजनं त्रिणयनं रक्ताम्बरोल्लासिनीं नाना ऐं ह्रीं श्रीं अमृताम्बोनिधये नमः। ॐ ऐं ह्रीं श्रीं रत्नद्वीपाय नमः। ॐ ऐं ह्रीं श्रीं महोद्यानाय नमः। ॐ ऐं ह्रीं श्रीं सन्तानवाटिकायै नमः। नत्यै नमः। हरेश्वरोपनादं पूजयामि। जानन्द्रयम्बा श्रीपादकां पूजयामि। नैऋतौ कोल्लापुरपीठं पूजयामि। कोल्लापुरेश्वरोपनाथं पूजयामि। कोल्लापुरयम्बा श्रीपादकां पूजयामि। पश्चिमे पूर्णगिरिपीठं पूजयामि। पूर्णगिरीश्वरोपनाथं पूजयामि। पूर्णगिरियम्बा श्रीपादकां पूजयामि। वायव्ये चौकरपीठं पूजयामि। चण्डिकां पूजयामि। असिताङ्गभैरवं पूजयामि। ऋडुभैरवं पूजयामि। चण्डभैरवं पूजयामि। क्रोधभैरवं पूजयामि। उन्मत्तभैरवं पूजयामि। वामभागे प्रत्यक्षदेवता महाकालीं महालक्ष्मीं पूजयामि। अनयोर्मध्ये महासरस्वतीं महात्रिपुरसुन्दरीं राजराजेश्वरीं जगदम्बिकां त्रिपुरसुन्दरीं पूजयामि। ॐ ऐं ह्रीं श्रीं दुर्गायै नमः। ॐ ऐं ह्रीं श्रीं चण्डिकायै नमः। ऐं ह्रीं श्रीं उषद्वीपनिवासिन्यै रक्तकोटिकायै नमः। ॐ ऐं ह्रीं श्रीं लक्षद्वीपनिवासिन्यै धूमावत्यै नमः। ॐ ऐं ह्रीं श्रीं जम्बोद्वीपनिवासिन्यै हेमवत्यै नमः। ॐ ऐं ह्रीं श्रीं इलावर्तकनिवासिन्यै सौरकोटिकायै नमः। ॐ ऐं ह्रीं वेदुमालावर्षनिवासिन्यै सिद्धलक्ष्म्यै नमः। हिरण्यैकवर्षनिवासिन्यै तेजोवत्यै नमः। गुरुवर्षनिवासिन्यै शृङ्गारकोटिकायै नमः। దుర్గమ్మ తల్లి నీ శిరస్సు మా శిరస్సు వంచి నీ పాదాలకు శతకోటి వందనాలు పరిపరి విధములాపన మిల్లును దుర్గే స్మృతాహరతి వీతి మశేష జంతో స్వస్తే స్ప్రదామదేవ दारिद्र्यलक्षवयारिणि गात्ररम्या सर्वोपकारकरणाय सदावेशे सर्वशक्ति समन्विते सर्वभ्यस्त्राहिणाय विदुर्गाय विनमामि सचराचरम्